प्रधानमन्त्रिणः लोकसभानिर्वाचनानुगुणं दक्षिणाभियानम् अनुवर्तमानं। केरलस्य अलाथुरे अथ च त्रिशूरे कुर्यात् निर्वाचनजनसभाः। सायं तमिलनाडुराज्यस्य तिरुवनन्तपुरम् इत्यत्र अपि स्यात् तदीया जनसभा। नैर्वाचनरणे उत्तराखण्डराज्यस्य मसूरीनगरे भाजपादलाध्यक्षस्य जेपी नड्डा इत्यस्य नैर्वाचनपरं स्यात् सम्बोधनं। तत्रैव अमितशाहः त्रिपुरा मणिपुर राजस्थानराज्येषु कुर्यात् जनसभाः। राजनाथसिंहस्य जम्मू इत्यत्र भवेत् निर्वाचनप्रचारयात्रा। मनसुखमाण्डवीयाः तावत् पोरबन्दरे कुर्यात् नामाङ्कनमद्य। विपक्षिदलानि अपि प्रचारे पूर्णशक्त्या संलग्नानि सन्ति। राहुल गान्धी अद्य वायनाड इत्यत्र कुर्यात् जनसभां। बसपा इत्येतस्य दलस्य अध्यक्षा उत्तरप्रदेशस्य मोरादाबादे कुर्यात् जनतागोष्ठीं। तत्रैव प्रियंका गान्धेः राजस्थानस्य अलवरनगरे भवेत् मार्गप्रदर्शनयात्रा। केजरीवालस्य न्यायिकनिगडनस्य अद्य अन्तिमः दिवसः। प्रवर्तननिदेशालयस्य निगडनविरुद्धां याचिकामालक्ष्य उच्चतमन्यायालयः कुर्यात् वादश्रवणम् अद्य। मनीष सिसोदिया इत्यस्य मुक्तियाचिकाम् आधृत्य अपि अवधानं। तत्रैव केन्द्रीयान्वेषणाभिकरणद्वारा के कविता इत्यसौ अपि न्यायालये स्यात् उपस्थिता। संयुक्तराज्यामेरिकादेशस्य इस्राएलदेशाय कठोरः सन्देशः। उक्तं यत् ईरानदेशे आक्रमणे सति इस्राएलपक्षेन भविष्यति तदीयः सहयोगः इति। सुरक्षापरिषदि तावत् ईरानदेशः आक्रमणाय उत्तरदायी इत्यस्यां दिशि तु भवेत् संयुक्तराज्यामेरिकीयं कार्याचरणम्। संयुक्तराष्ट्रप्रमुखः इस्राएलदेशे ईरानस्य आक्रमणानन्तरं धैर्येण आचरितुं कृतम् आह्वानम्। IPL इति क्रिकेट् प्रतियोगितायां रोहित शर्मणः शतकम् असफलं सिद्धम्। चेन्नई सुपर किंग्स दलेन मुम्बै इंडियन्स दलं 20 धावनाङ्कैः पराजितम्। अद्य तावत् बेङ्गलूरु नगरे सनराइजर्स हैदराबाद दलस्य रॉयल चैलेंजर्स बेङ्गलूरु दलेन समं भवेत् साम्मुख्यम्। अभिवादे, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। लोकसभा निर्वाचनानि आलक्ष्य राजनीतिकदलानि सबलं प्रचारं कुर्वन्ति। एप्रिल मासस्य 19 दिनाङ्के प्रथमचरणस्य मतदानं भविष्यति। सर्वेषां दलानां नेतारः मतदातॄन् आक्रष्टुं रताः सन्ति। भाजपादलस्य मुख्यप्रचारकः प्रधानमन्त्री नरेन्द्र मोदी दलस्य प्रत्याशिनां पक्षे अनारतं प्रचाररतः दृश्यमानः अस्ति। भाजपादलस्य दक्षिणाभियानम् इत्येतदन्तर्गतं प्रधानमन्त्री अद्य केरल तमिलनाडु राज्ययोः नैर्वाचनयात्रायां भवेत्। प्रधानमन्त्री अद्य सर्वादौ केरलस्य त्रिशूरस्थिते अलाथुरं यास्यति। प्रधानमन्त्री अत्र अलाथुर त्रिशूर लोकसभासनेषु प्रत्याशिने TN सरासु इत्येतस्मै अथ च सुरेश गोपी इत्यस्मै जनसभाः करिष्यति। तथा च प्रधानमन्त्री तिरुवनन्तपुरम जनपदस्य अट्टिङ्गल् इत्यत्र अपि यास्यति, यत्र सः अट्टिङ्गल् तिरुवनन्तपुरम निर्वाचनक्षेत्राभ्यां केन्द्रीयमन्त्रिणोः V मुरलीधरन् राजीव चन्द्रशेखरयोः समर्थने जनसभाः कुर्यात्। केरलराज्यात् परं प्रधानमन्त्री तमिलनाडुराज्यं प्रति गच्छेत्। प्रधानमन्त्री तत्र सायं तिरुनेलवेली इत्यत्र एकां जनसभामपि सम्बोधयेत्। तमिलनाडुराज्ये सर्वेषु 39 आसनेषु प्रथमचरणे एप्रिल मासस्य 19 दिनाङ्के मतदानं भविष्यति इति अवधातव्यम्। प्रधानमन्त्री नरेन्द्र मोदी मध्यप्रदेशस्य ह्यः होशंगाबाद नगरे विशाल जनसभां सम्बोधितवान्। संविधाननिर्मातृषु प्रमुखाय भारतरत्नोपाधिभूषिताय डॉ भीमरावाम्बेडकरवर्याय ह्यः तदीय जन्मजयन्त्यवसरे श्रद्धाञ्जलिमर्पयता प्रधानमन्त्रिणा कांग्रेसदले बाबासाहेब आम्बेडकरम् आलक्ष्य अपमानारोपः कृतः। संवैधानिकमूल्यानि आधृत्य अवहेलनापरे कांग्रेसदले सवाक्प्रहारं प्रधानमन्त्री निगदितवान् यत् भीमरावाम्बेडकर संविधानकारणात् एव निर्धनपुत्रः मोदी अत्र ईदृक्स्थित्याम् आगतः इति। प्रधानमन्त्रिणा कांग्रेसनेतृवर्गस्य वक्तव्येषु अपि प्रहरणं विहितं, यत्र देशः जाज्वल्यमानः क्रियमाणः अस्ति इत्येवं बहुधा प्रतिपादितमासीत्। ये 14 में भी बोलते थे कभी आग लगी क्या, ये 19 में भी बोलते थे कभी आग लगी क्या, ये राम मंदिर के लिए भी बोलते थे कभी आग लगी क्या, ये 370 के लिए भी बोलते थे आग लगी क्या। बस देश को डराओ, घबराओ, भ्रम फैलाओ। भाइयों और बहनों, आग देश में नहीं लगी, आग जलन उनके दिलों में लगी है।
ये जलन उनके दिल और दिमाग में ऐसे भरी पड़ी है कि वो उनको अंदर से जलाती जा रही है। साम्प्रतिकीं वैश्विका स्थिरताम् अथ दिनानुदिनगतान् नवीनविकासपदक्षेपान् च उद्धृत्य प्रधानमन्त्रिणा अत्र उक्तं यत् एतादृशपरिस्थित्यां दृढः शक्तिसंभृतः च भारतदेशः अत्यावश्यकः अस्ति। परम् इण्डी इत्येतया विविधदलीयसंयुत्या देशः तथा दृढः शक्तिसम्पन्नः च न जायेत। युद्ध हो, अराजकता हो, अनिश्चितता की स्थिति, चारों तरफ एक धुंधला वातावरण बन गया है, आशंका का वातावरण बन गया है। हर कोई भय के साए में दुनिया में रह रहा है। कब क्या होगा, कौन सी मुसीबत आएगी, दुनिया थर थर कांप रही है। ऐसी दुनिया के लिए एक मजबूत और शक्तिशाली भारत बहुत जरूरी है। ये काम क्या एक अस्थिर, कमजोर, भ्रष्ट, स्वार्थी नेताओं का इंडी गठबंधन मजबूती का काम कर सकता है क्या? देश को मजबूत बना सकता है क्या? अरे जो पार्टी खुद को मजबूत नहीं बना सकती, वो देश को क्या मजबूत बनाएगी? प्रधानमंत्री भाजपा इत्येतस्य दलस्य संकल्पपत्र वैशिष्ट्यं विस्तरेण प्रबोधितवान्। असौ सर्वेषां विभागानां विकासार्थं संकल्पपत्रे समाविष्टान् योजनाबिन्दून् चर्चितवान्। सहैव प्रधानमन्त्रिणा इण्डी इति विविधदलीयसंयुतेः निर्वाचनपरघोषणापत्रादिकं प्रबलतया भर्सितवान् अपि। एकस्मिन्नेव क्षणे दारिद्र्यनिवारणस्य राहुलगान्धेः प्रतिज्ञां संस्मार्य प्रधानमन्त्री उक्तवान् यत् देशः पृच्छति यत् एषः राजकुलोत्पन्नः ऐन्द्रजालिकः एतावद्भ्यः वर्षेभ्यः क्व निह्नुतः आसीत् इति। लोकसभा निर्वाचनानि आलक्ष्य भाजपादलस्य राष्ट्रीय अध्यक्षः जेपी नड्डा अद्य उत्तराखण्डस्य मसूरीनगरे जनसभां कुर्यात्। सः मसूरी इत्यत्र गान्धी चौक इति स्थले विशालजनसभां सम्बोधयेत्। तत्र भाजपा कार्यकर्तृषु महान् उत्साहः दरीदृश्यते। गृहमन्त्री अमित शाहः छत्तीसगढ़ राज्यस्य राजनांदगांव इत्यस्य खैरागढ़ क्षेत्रे जनसभाम् एकां सम्बोधितवान्। अमित शाहः अवदत् यत् केन्द्रे मोदी प्रशासनेन गत 10 वर्षेषु नक्सलवाद इत्येतस्य उन्मूलनार्थं महनीयं कार्यम् अनुष्ठितम् इति। अतः अग्रिमे कार्यकाले तावत् छत्तीसगढ़ राज्यतः नक्सलवाद इत्येतस्य समग्रतया समाप्तिः स्यात् इत्यपि तदीयं कथ्यम्। 10 साल के अंदर मोदी जी ने नक्सलवाद को पूरे देश से समाप्त किया है। एक उसकी पूंछ बची है सिर्फ छत्तीसगढ़ में। मैं आपको विश्वास दिलाता हूं, मोदी जी को तीसरी टर्म दे दीजिए, 3 साल में नक्सलवाद को हम समाप्त कर देंगे, छत्तीसगढ़ से समाप्त कर देंगे। भारतीय जनता पार्टी की सरकार ने राजनांदगांव के अंदर मेडिकल कॉलेज बनाया है। हमने यहां एक शुगर फैक्ट्री खोला था, भूपेश कक्का ने बंद कर दिया और हमारी सरकार फिर से उसको चालू करने का काम कर रही है। भाजपा इत्येतेन दलेन लोकसभा निर्वाचनार्थं संकल्पपत्र नामधेयं स्वकीयं घोषणापत्रं प्रकाशितमस्ति। एतस्य निर्वाचनपरस्य दलीय घोषणापत्रस्य प्रकाशनक्रमे प्रधानमन्त्रिणं नरेन्द्रमोदिनं समेत्य भाजपा इत्येतत् दलीयः राष्ट्रीयाध्यक्षः जेपी नड्डा, दलस्य एव निर्वाचनघोषणापत्रसमितेः अध्यक्षः रक्षामन्त्री च राजनाथसिंहः, केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः अथ अन्ये च बहवः वरिष्ठनेतारः तत्र उपस्थिताः आसन्। एतस्मिन् घोषणापत्रे तावत् भाजपा इत्येतेन दलेन ज्ञान इत्येतान् अर्थात् निर्धनान्, युवजनान्, खाद्यप्रदातृवर्गं, महिलाशक्तिं च आश्रित्य स्वकीयम् अवधानं विशेषतः केन्द्रीकृतमस्ति इति अवधातव्यं हि तथ्यम्। भाजपादलस्य मुख्यप्रचारकः रक्षामन्त्री राजनाथसिंहः अद्य जम्मूकश्मीरे निर्वाचनप्रचारं कुर्यात्। राजस्थानसिंहः जम्मू इत्यस्य कठुआ, उधमपुर, डोडा संसदीयक्षेत्राणां बसुहली इत्यत्र
निर्वाचनपरां जनसभाम् अपि सम्बोधयेत्। तावत् प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् एतत् संकल्पपत्रं वस्तुतः विकसितभारतस्य युवशक्तेः, महिलाशक्तेः, निर्धनवर्गस्य, कृषकसमूहस्य च शक्तीकरणे अधिकम् अवधानं करोति इति। एतस्मिन् घोषणापत्रे संकल्पपत्राभिधेये वस्तुतः अवसराणां परिवर्धने, अवसरीयगुणसंवर्धने च बहुवधिकं बलं दत्तमस्ति। हमारा फोकस डिग्निटी ऑफ लाइफ उस पर है, हमारा फोकस क्वालिटी ऑफ लाइफ उस पर है, हमारा फोकस निवेश से नौकरी पर भी है। इस संकल्प पत्र में क्वांटिटी ऑफ अपॉर्चुनिटीज और क्वालिटी ऑफ अपॉर्चुनिटीज दोनों पर बहुत जोर दिया गया है। केन्द्रीय मंत्री अनुराग सिंह ठाकुरः वदत् यत् गत 10 वर्षेषु वयं यत् उक्तवन्तः तत् पूर्णतां प्रति अपि प्रापितवन्तः, अथ अधुना वयं यदपि उक्तवन्तः तदपि सर्वथा पूर्णतां प्रति निश्यामः इति। गत 10 वर्षेषु सेवा, सुशासन, निर्धन कल्याण विषयेषु अस्मदीयप्रशासनं कार्यजातम् अनुष्ठितवत्। असौ एतदपि अवदत् यत् प्रधानमन्त्री नरेन्द्र मोदी अनारतं तृतीयक्रमम् आरभेत तदा असौ आगामिषु 3 वर्षेषु एव भारतं विश्वस्य तृतीय बृहत्तमार्थव्यवस्थायुतं देशं निर्मीयात् इति। दिल्ली मद्यनीति प्रकरणे उच्चतम न्यायालयस्य वादनिर्णयं विरुध्य अरविंद केजरीवालस्य याचिकायाम् अद्य तावत् उच्चतम न्यायालयस्य न्यायाधीशयोः संजीव खन्ना, दीपांकर दत्ता इत्येतयोः पीठम् अद्य वादश्रवणं कुर्यात्। मद्यनीतिगत भ्रष्टाचार प्रकरणे दिल्ल्याः उच्च न्यायालयः प्रवर्तन निदेशालयेन निगडनं विरुध्य केजरीवालस्य याचिका निरस्ता आसीत्। तेन उक्तं यत् प्रथमदृष्ट्या प्रवर्तन निदेशालयस्य आरोपेषु तथ्यानि दृश्यन्ते यत् मुख्यमन्त्रित्वेन विशिष्टमद्यनिर्माणिभ्यः लाभमर्जितुम् आम आदमी पार्टी इत्येतस्य च मुख्यसंयोजकत्वेन आभेयनिर्माणिभ्यः लब्धराशेः गोवा विधानसभा निर्वाचने प्रयोगक्रमे केजरीवालस्य महती भूमिका आसीत् इति। इस्राएलदेशे ईरानदेशस्य आक्रमणात् परं विदेशमन्त्री डॉक्टर एस जयशंकरः ईरानदेशस्य विदेशमन्त्रिणा हुसैन अमीर अब्दुल्लाहियन् इत्येतेन सह दूरभाषपरं संवादं साधितवान्। संवादक्रमे विदेशमन्त्री डॉक्टर एस जयशंकरः ईरानदेशीय नियन्त्रणे जाते इस्राएलदेशस्य MSC एरीज़ इत्येतस्मिन् जलपोते अन्तःस्थितान् 17 भारतीयचालकान् विमुक्तुमपि चर्चितवान्। अत्र विदेशमन्त्री डॉक्टर एस जयशंकरः आक्रमणगत संघर्षापेक्षया कूटनीतेः अधिकमहत्त्वस्य प्राधान्यं विशेषतः चर्चितवान्। विदेशमन्त्री इस्राएलदेशस्य विदेशमन्त्रिणा सह इस्राएल कार्ड् इत्येतेन सह अपि संवादं साधितवान्। संवादावधौ विदेशमन्त्री डॉक्टर एस जयशंकरः ह्यस्तने घटनाक्रमे भारतस्य चिन्ताम् अपि प्रस्तुतवान्। उभौ विदेशमन्त्रिणौ व्यापकक्षेत्रीयस्थित्यां विशेषतः चर्चितवन्तौ। सहैव उभौ नेतारौ परस्परसम्पर्कं साधयितुमपि सहमतिं प्रकटितवन्तौ। IPL इति क्रिकेट क्रीडा प्रतियोगितायां विगतदिने क्रीडिते द्वन्द्वे चेन्नई सुपर किंग्स इत्येतेन दलेन मुम्बईनगरस्य वानखेडे क्रीडाङ्गणे मुम्बई इंडियन्स् इत्येतत् दलं 20 धावनाङ्कैः पराजितम्। पूर्वं क्रीडता चेन्नई सुपर किंग्स इत्येतद्दलं 6,200 धावनाङ्कान् समार्जयत्, यदि प्रत्युत्तरे मुम्बई इंडियन्स् इत्येतद्दलं 86,100 धावनाङ्कान् एव अर्जितुम् अभवत् समर्थम्। यद्यपि रोहित शर्मणा विशिष्टप्रदर्शनं कुर्वता शताधिकधावनाङ्काः एकाकिना इव निर्मिताः, परम् अन्ततः लक्ष्यतः मुम्बई इंडियन्स् इत्येतद्दलं स्पर्धायाम् एतस्यां 20 धावनाङ्कानां पृष्ठत्वं न प्रपूरयितुम् अर्हम् असिद्ध्यत्। तावत् प्रतियोगितायाम् अद्य सनराइजर्स हैदराबाद इत्येतद्दलं रॉयल चैलेंजर्स बेंगलूरु इत्येतद्दलविरुद्धं स्पर्धेत। एतद्विवार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।